पितृदोष को शांत करने का मंत्र। ऐसा देखा जाता है कि किसी किसी परिवार में प्राय अशांति बनी रहती है। परिवार में वृद्धि, उन्नति व सुख समृद्धि में भी रुकावट आती रहती है। इन सब का कारण पितृदोष बताया जाता है। इसके लिए एक ऐसा विशेष मंत्र है जिसका जाप करने अथवा श्रवण करने से पितृदोष शांत होता है तथा पूर्वजों का भरपूर आशीर्वाद मिलता है। इसके फलस्वरूप जीवन में सुख समृद्धि तो आती ही है, परिवार में व्याप्त शांति, अनेक प्रकार की बाधाओं की निवृत्ति भी होती है। अमावस्या व पितृपक्ष के दौरान यह जाप विशेष फलप्रद होता है। आइए मंत्र जप प्रारंभ करें। देवताभ्यः पितृभ्यः च महायोगिभ्यः चैव नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च
महायोगिभ्यः चैव नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः चैव नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च
महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः चैव नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वाधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च
महायोगिभ्यः एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च नमः स्वाहाय स्वधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यः च महायोगिभ्यः एव च
नमः स्वाहाय स्वाधाय नित्यमयेव नमो नमः।